अनादिनिधनं देवं जगत्कारणमीश्वरं प्रपद्ये सत्यसङ्कल्पं नित्यविज्ञानविग्रहम्। संशयो नाम कः कतिविधः। एकस्मिन् धर्मिणि विरुद्धनानाधर्मवैशिष्ट्य अवगाहिज्ञानं संशयः। यथा अयं स्थाणुः पुरुषो वा इति। स च संशयः त्रिविधः: साधारणधर्मज्ञानजन्यः, असाधारणधर्मज्ञानजन्यः, विप्रतिपत्तिवाक्याधीनः इति। साधारणधर्मज्ञानजन्यं संशयं सोदाहरणं दर्शयत। स्थाणुत्वपुरुषत्वाभ्यां सहचरितस्य उच्चैस्त्वस्य पुरोवर्तिनि धर्मिणि ज्ञानात् अयं स्थाणुः पुरुषो वा इत्याकारकः संशयः जायते। अत्र उच्चैस्त्वं परस्परविरुद्धकोटिद्वयसमानाधिकरणः साधारणधर्मः। स्थाणुत्वं पुरुषत्वम् इति परस्परविरुद्धकोटिद्वयं, ताभ्यां समानाधिकरणम् उच्चैस्त्वम् इति। एवं धूमतदभावसहचरितस्य वह्नेः पर्वते दर्शनात् पर्वतः धूमवान् न वा इति संशयः उदेति। अत्र परस्परविरुद्धकोटिद्वयसमानाधिकरणः धर्मः वह्निः, परस्परविरुद्धकोटिद्वयं धूमतदभावौ। एवं रज्जुसर्प उभयसहचरितस्य वक्राकृतिविशेषस्य पुरोवर्तिनि वस्तुनि दर्शनात् अयं रज्जुः सर्पो वा इत्याकारकः संशयो जायते। अत्र परस्परविरुद्धकोटिद्वयं रज्जुत्वं सर्पत्वमिति। तदुभयसमानाधिकरणः साधारणधर्मः वक्राकृतिविशेषः। एवं शुक्तिरजत उभयसाधारणं चाकचक्यं पुरोवर्तिनि दृष्टवतः जनस्य इयं शुक्तिः रजतं वा इत्याकारकः संशयः उदेति। अत्र परस्परविरुद्धकोटिद्वयं शुक्तित्वं रजतत्वमिति। तदुभयसमानाधिकरणः साधारणधर्मः चाकचक्यम्। उपलभ्यमानत्वरूपसाधारणधर्मज्ञानात् संशयोत्पादं सोदाहरणं दर्शयत। सत्यं नदीजलम् उपलभ्यते, असत्यं मरुमरीचिकादिकम् उपलभ्यते। अतः उपलभ्यमाने जगति संशयः उत्पद्यते, किमिदं जगत् सत्यम् उत असत्यम्। अत्र विरुद्धकोटिद्वयं सत्यत्वम् असत्यत्वमिति। तदुभयसमानाधिकरणः साधारणधर्मः उपलभ्यमानत्वम्। अनुपलभ्यमानत्वरूपसाधारणधर्मज्ञानात् संशयोत्पादं सोदाहरणं दर्शयत। सत्यं मृत्तिकान्तरितजलं नोपलभ्यते, असत्यं गगनकुसुमं नोपलभ्यते। अतः अनुपलभ्यमाने स्वर्गनरकादौ संशयः जायते, स्वर्गनरकादि सत्यम् उत असत्यम् इति। अत्र विरुद्धकोटिद्वयं सत्यत्वम् असत्यत्वमिति। तदुभयसमानाधिकरणः साधारणधर्मः अनुपलभ्यमानत्वम्। असाधारणधर्मज्ञानात् संशयोत्पादं सोदाहरणं निरूपयत। मनुष्यपक्ष्यादिषु प्राणिषु न विद्यते क्षतसंरोहणम्। मृत्तिका जल अग्न्यादिषु अप्राणिषु अपि न विद्यते क्षतसंरोहणम्। तच्च क्षतसंरोहणं वृक्षगुल्मादिषु दृश्यते। अतः संशयः जायते, वृक्षगुल्मादिः प्राणी उत अप्राणी इति। अत्र विरुद्धकोटिद्वयं प्राणित्वम् अप्राणित्वमिति। तदुभय अवृत्तिः असाधारणः धर्मः क्षतसंरोहणम् इति। एवं उपकारिषु सुहृत्सु अपकारिषु वैरिषु च अविद्यमानस्य औदासीन्यस्य भिक्षुषु दर्शनात् संशयः जायते,
भिक्षवः उपकारिणः अथवा अपकारिणः इति। अत्र विरुद्धकोटिद्वयम् उपकारित्वम् अपकारित्वमिति। तदुभय असाधारणधर्मः औदासीन्यमिति। विप्रतिपत्तिवाक्यात् संशयोत्पादं सोदाहरणं निरूपयत। वेदः पौरुषेयः इति वाक्यश्रवणोत्तरं वेदः अपौरुषेयः इति च वाक्यश्रवणोत्तरं मध्यस्थस्य जनस्य संशयः उत्पद्यते। वेदः पौरुषेयः अथवा अपौरुषेयः इति। एषः विप्रतिपत्तिवाक्यजन्यः संशयः। परस्परविरुद्धार्थप्रतिपादकवाक्यद्वयं विप्रतिपत्तिः इत्युच्यते। प्रयोजनं नाम किम्? पुरुषप्रवृत्तिप्रयोजक इच्छाविषयः प्रयोजनम् इत्युच्यते। यमर्थमधिकृत्य प्रवर्तते तत्प्रयोजनम् इति न्यायसूत्रम्। पुरुषस्य अशनपानादिप्रवृत्तिप्रयोजिका अशनपानादि इच्छा तृप्ति इच्छा च। तद्विषयः अशनपानादिः तृप्तिश्च प्रयोजनम्। प्रयोजनं द्विविधं मुख्यगौणभेदेन। प्रयोजनस्य द्वैविध्यं सोदाहरणं दर्शयत। प्रयोजनं द्विविधं मुख्यं गौणं चेति। इच्छान्तर अनधीन इच्छा विषयः मुख्यप्रयोजनं। यथा सुखं दुःखनिवृत्तिश्च। सुखस्य अनुभवमात्रेण सुखेच्छा जायते, न पुनः इच्छान्तरवशात् सुखेच्छा जायते। अतः इच्छान्तर अनधीन इच्छा विषयः सुखम्। एवं दुःखनिवृत्ति इच्छा अपि दुःखनिवृत्त्यनुभवमात्रेण जायते। अतः इच्छान्तर अनधीन इच्छा विषयः दुःखनिवृत्तिः मुख्यं प्रयोजनम्। इच्छान्तर अधीन इच्छा विषयः गौणप्रयोजनम्। यथा अशनपाकजलाहरणादयः सुखस्य दुःखनिवृत्तेर्वा साक्षात् परम्परया साधनानि गौणप्रयोजनानि भवन्ति। तृप्तिसुखं क्षुत्पीडानिवृत्तिं वा अभिलषन् एव पुरुषः तत्साधनं भोजनं चिकीर्षति। ततः भोजनसाधनं पाकं कर्तुमिच्छति। ततः तत्साधनं जलाहरणादिकम् इच्छति, तत्र प्रवर्तते। इत्थं सुखस्य दुःखनिवृत्तेर्वा कारणीभूताः भोजनपाकादयः इच्छान्तर अधीन इच्छा विषयाः गौणप्रयोजनानि भवन्ति। दृष्टान्तलक्षणबोधकं न्यायसूत्रं किम्? लौकिकपरीक्षकाणां यस्मिन्नर्थे बुद्धिसाम्यं सः दृष्टान्तः इति। लौकिकाः नैसर्गिकबुद्धिमत्वेऽपि शास्त्रपरिशीलनाधीन बुद्ध्यतिशयरहिताः। परीक्षकाः नैसर्गिकबुद्धिमत्ता शास्त्रपरिशीलनाधीन बुद्ध्यतिशय उभयसम्पन्नाः। एते परीक्षकाः प्रमाणैः तर्केण च अर्थं परीक्षितुमर्हन्ति। एतेषां लौकिकानां परीक्षकाणां च यस्मिन् विषये समानबुद्धिः भवति सः दृष्टान्तः। यथा वह्निमन्महानसम् इति समानबुद्धिः लौकिकपरीक्षकाणां। वह्निशून्यः ह्रदनद्यादिः इति समानबुद्धिः लौकिकपरीक्षकाणाम्। अतः पर्वतो वह्निमान् धूमात् इत्यत्र महानसं दृष्टान्तः भवति। अयं प्रदेशः वह्निशून्यः धूमशून्यत्वात् इत्यत्र ह्रदनद्यादिः दृष्टान्तः भवति। दृष्टान्तस्य द्वैविध्यं सोदाहरणं दर्शयत। दृष्टान्तः द्विविधः, अन्वयदृष्टान्तः व्यतिरेकदृष्टान्तः इति। यम् अर्थं साध्यसाधन उभयवत्तया लौकिकाः परीक्षकाश्च बुध्यन्ते सः अर्थः अन्वयदृष्टान्तः। यथा पर्वतो वह्निमान् धूमात् इत्यत्र
महानसं वह्निमत्वेन धूमवत्वेन च लौकिकानां परीक्षकाणामपि अनुमतम्। यम् अर्थं साध्याभाववत्तया साधनाभाववत्तया च लौकिकाः परीक्षकाः अपि बुध्यन्ते, सः अर्थः व्यतिरेकदृष्टान्तः। यथा पर्वतो वह्निमान् धूमाद् इत्यत्र नदी। जीवच्छरीरं सात्मकं प्राणादिमत्वात् इत्यत्र कीदृशदृष्टान्तः वर्तते? जीवच्छरीरं सात्मकं प्राणादिमत्वात् इत्यत्र काष्ठलोष्टादिकं व्यतिरेकदृष्टान्तः। अत्र अन्वयदृष्टान्तः न विद्यते। परमाणुः कस्यचित् प्रत्यक्षः प्रमेयत्वात् इत्यत्र कीदृशदृष्टान्तः? परमाणुः कस्यचित् प्रत्यक्षः प्रमेयत्वात् इत्यत्र घटः अन्वयदृष्टान्तः वर्तते, व्यतिरेकदृष्टान्तः न वर्तते। सिद्धान्तो नाम कः? कतिविधः? प्रामाणिकत्वेन अभ्युपगतः अर्थः सिद्धान्तः इत्युच्यते। तन्त्राधिकरण अभ्युपगमसंस्थितिः सिद्धान्तः इति न्यायसूत्रम्। स च सिद्धान्तः चतुर्विधः: सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तः इति। सर्वतन्त्रसिद्धान्तं सोदाहरणं निरूपयत। सर्वतन्त्रसम्मतः यः सः सर्वतन्त्रसिद्धान्तः इत्युच्यते। सर्वतन्त्राविरुद्धः तन्त्रे अधिकृतोऽर्थः सर्वतन्त्रसिद्धान्तः इति न्यायसूत्रम्। यथा घ्राणादीनि इन्द्रियाणि प्रमाणानि, गन्धादयः इन्द्रियार्थाः, पृथिव्यादीनि भूतानि, प्रमाणैः अर्थस्य ग्रहणम् इति। एतच्च सर्वेषु तन्त्रेषु न्यायसाङ्ख्यमीमांसादिषु बौद्धजैनचार्वाकेषु च अङ्गीकृतम्। अतः सर्वतन्त्रसिद्धान्तः भवति। प्रतितन्त्रसिद्धान्तं सोदाहरणं निरूपयत। समानतन्त्रसम्मतः परतन्त्र असम्मतः यः अर्थः सः प्रतितन्त्रसिद्धान्तः इत्युच्यते। अत्र न्यायसूत्रम् समानतन्त्रसिद्धः परतन्त्र असिद्धः प्रतितन्त्रसिद्धान्तः इति। यथा वेदः पौरुषेयः इति। इदञ्च न्यायदर्शनस्य तत्समानतन्त्रस्य वैशेषिकदर्शनस्य च सम्मतम्, परतन्त्रस्य मीमांसादर्शनस्य तु न सम्मतम्। तन्मते वेदः नित्यः अपौरुषेयः इति सिद्धान्तात्। न्यायवैशेषिकयोः युक्तिप्राधान्यात् समानतन्त्रत्वम्, मीमांसाशास्त्रस्य तु श्रुतिप्राधान्यात् न्यायापेक्षया परतन्त्रत्वम्। एवं घ्राणरसनचक्षुरादीनि पञ्चेन्द्रियाणि इति न्यायदर्शनस्य प्रतितन्त्रसिद्धान्तः। एतत् वैशेषिकदर्शनस्य सम्मतम्, परतन्त्रस्य साङ्ख्यदर्शनस्य तु न सम्मतम्। साङ्ख्यदर्शने एकादशेन्द्रियगणस्य अहङ्कारपरिणामस्य अभौतिकत्वम् इति सिद्धान्तः। न्यायदर्शने आरम्भवादः, साङ्ख्यदर्शने परिणामवादः अङ्गीकृतः। अतः साङ्ख्यदर्शनं न्यायापेक्षया परतन्त्रम्। अधिकरणसिद्धान्तं सोदाहरणं निरूपयत। प्राकरणिकार्थान्तरसिद्धिमूलभूतः अर्थः अधिकरणसिद्धान्तः इति उच्यते। अत्र न्यायसूत्रं यत्सिद्धौ अन्यप्रकरणसिद्धिः सोऽधिकरणसिद्धान्तः इति। यथा क्षित्यङ्कुरादीनां कर्ता अस्ति इति अधिकरणसिद्धान्तः। एतत् सिद्धौ सत्यामेव प्राकरणिकानि अर्थान्तराणि ईश्वरस्य एकत्वसर्वज्ञत्वादीनि सिद्ध्यन्ति, अन्यथा न सिद्ध्यन्ति।
एवम् इन्द्रियातिरिक्तः आत्मा इति न्यायदर्शनस्य अधिकरणसिद्धान्तः। एतत् सिद्धौ सत्यामेव इन्द्रियाणां नानात्वं नियतविषयग्राहकत्वम् इत्यादीनि अर्थान्तराणि सिद्ध्यन्ति, अन्यथा न सिद्ध्यन्ति। अभ्युपगमसिद्धान्तं सोदाहरणं प्रतिपादयत। अपरीक्षितत्वे सति विशेषान्तरपरीक्षणाय अभ्युपगतः अर्थः अभ्युपगमसिद्धान्तः इत्युच्यते। अत्र न्यायसूत्रम् अपरीक्षित अभ्युपगमात् तद्विशेषपरीक्षणम् अभ्युपगमसिद्धान्तः इति। यथा अस्तु शब्दः द्रव्यं तथापि सः शब्दः अनित्यः इति नैयायिकानाम् अभ्युपगमसिद्धान्तः। अत्र नैयायिकेन शब्दे नित्यत्वस्य परीक्षणाय द्रव्यत्वम् अपरीक्ष्य एव अभ्युपगम्यते। अतः अयम् अभ्युपगमसिद्धान्तः। अवयवो नाम कः, कतिविधः, सोदाहरणं दर्शयत। पुरुषान्तर अनुमितिप्रयोजक वाक्यपञ्चकसमुदायैकदेशः अवयवः इत्युच्यते। स च पञ्चविधः: प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनमिति। यथा वृक्षपर्वतादयः उपादानाभिज्ञकर्तृकाः इति प्रतिज्ञावाक्यम्। उत्पत्तिमत्वात् इति हेतुः। यद्यत् उत्पत्तिमत् तत्तत् उपादानाभिज्ञकर्तृकम्, यथा प्रासादभवनादि इत्युदाहरणम्। तथा वृक्षपर्वतादयः इति उपनयः। तस्मात् तथा इति निगमनम्। प्रतिज्ञावाक्यस्य प्रयोगानन्तरं कस्याः आकाङ्क्षायाः शमनाय हेतुवाक्यं प्रयुज्यते। कुतः इति साधनताकाङ्क्षाशमनाय हेतुवाक्यं प्रयुज्यते। हेतुवाक्यप्रयोगानन्तरं कस्याः आकाङ्क्षायाः शमनाय उदाहरणप्रयोगः क्रियते। कथमस्य गमकत्वम् इति गमकत्व आकाङ्क्षाशमनाय उदाहरणप्रयोगः क्रियते। उदाहरणप्रयोगानन्तरं कस्याः आकाङ्क्षायाः शमनाय उपनयवाक्यप्रयोगः क्रियते। व्याप्तं वस्तु पक्षे वर्तते न वा इति पक्षधर्मत्व आकाङ्क्षाशमनाय उपनयप्रयोगः क्रियते। उपनयप्रयोगानन्तरं कस्याः आकाङ्क्षायाः शमनाय निगमनप्रयोगः क्रियते। हेतोः अबाधितत्वम् असत्प्रतिपक्षितत्वञ्च अस्ति न वा इत्याकाङ्क्षाशमनाय निगमनप्रयोगः क्रियते। न्यायो नाम कः, ततः अनुमित्युत्पादः केन क्रमेण भवति। पञ्चानाम् अवयवानां प्रतिज्ञा हेतूदाहरण उपनय निगमनानां समुदायः न्यायः परार्थानुमानम् इति उच्यते। यथाक्रमं न्यायप्रयोगात् श्रोतुः पुरुषस्य शाब्दबोधः जायते, ततः परामर्शः जायते, ततश्च अनुमितिः जायते इति क्रमः। स्वार्थानुमानप्रक्रियां दर्शयत। प्रत्यक्षतः व्याप्तिमनुभूय कालान्तरे व्याप्तिं स्मृत्वा क्वचित् साध्यं निश्चिनोति परीक्षिततत्त्वः जनः। यथा वह्निधूमयोः व्याप्तिं ज्ञात्वा कालान्तरे पर्वतसमीपं गतः जनः धूमं दृष्ट्वा धूमः वह्निव्याप्यः इति स्मृत्वा पर्वते वह्निं निश्चिनोति। परार्थानुमानप्रक्रियां प्रदर्शयत। परीक्षिततत्त्वः जनः व्याप्तिम् अज्ञातवते अन्यस्मै जनाय उपदिशति। न्यायोपदेशेन श्रोता अवगच्छति। यथा धूमः वह्निव्याप्यवान् इति ज्ञातवान् चैत्रः अज्ञातवते बालाय उपदिशति।
न्यायोपदेशेन श्रोता बालः अवगच्छति पर्वतः वह्निव्याप्य धूमवान् इति। ततः पर्वतो वह्निमान् इति अनुमिनोति। न्यायः कतिविधः? न्यायः द्विविधः अन्वयि-व्यतिरेकभेदेन। अन्वयव्याप्तिबोधक उदाहरणघटितः न्यायः अन्वयिन्यायः। व्यतिरेकव्याप्तिबोधक उदाहरणघटितः न्यायः व्यतिरेकिन्यायः इत्युच्यते। अन्वयिन्यायं सोदाहरणं दर्शयत। वृक्षपर्वतादयः उत्पत्तिमन्तः इति प्रतिज्ञा। सावयवत्वात् इति हेतुः। यद्यत् सावयवं तत्तत् उत्पत्तिमत् यथा वस्त्रादि इत्युदाहरणम्। तथा वृक्षपर्वतादयः इत्युपनयः। तस्मात् तथा इति निगमनम्। एवं पर्वतो वह्निमान् इति प्रतिज्ञा। धूमात् इति हेतुः। यो यो धूमवान् सः वह्निमान् यथा महानसम् इत्युदाहरणम्। तथा च अयं पर्वतः इत्युपनयः। तस्मात् तथा इति निगमनम्। अत्र उभयत्र न्यायप्रयोगे उदाहरणस्य अन्वयव्याप्तिप्रतिपादकत्वमेव अस्ति। अतः एषः अन्वयिन्यायः। व्यतिरेकिन्यायं सोदाहरणं दर्शयत। पृथिवी इतरेभ्यो भिद्यते इति प्रतिज्ञा। गन्धवत्वात् इति हेतुः। यत् पृथिवीतरेभ्यः न भिद्यते तत् न गन्धवत् यथा जलम् इत्युदाहरणम्। न चेयं तथा इत्युपनयः। तस्मात् तथा इति निगमनम्। अत्र न्यायप्रयोगे उदाहरणस्य व्यतिरेकव्याप्तिमात्रप्रतिपादकत्वात् अयं न्यायप्रयोगः व्यतिरेकिन्यायः इत्युच्यते। प्रतिज्ञाहेतूदाहरण उपनयनिगमनानां प्रत्येकं लक्षणानि दर्शयत। साध्यविशिष्टधर्मिप्रतिपादकवाक्यं प्रतिज्ञा। यथा पर्वतो वह्निमान् इति। लिङ्गप्रतिपादकं पञ्चम्यन्तवचनं हेतुः। यथा धूमात् इति। व्याप्तिप्रतिपादकवाक्यम् उदाहरणम्। यथा यो यो धूमवान् सः वह्निमान् यथा महानसम् इति। पक्षे लिङ्गोपसंहारः उपनयः। यथा तथा च अयम् इति। पक्षे साध्योपसंहारः निगमनम्। यथा तस्मात् तथा इति। उदाहरणवाक्यात् हेतोः कति रूपाणि प्रतिपाद्यन्ते? उदाहरणवाक्यात् व्याप्तिघटकतया सपक्षसत्वं विपक्ष असत्वमिति उभयं तदेकतरं वा प्रतिपाद्यते। उपनयवाक्यात् हेतोः किं रूपं प्रतिपाद्यते? उपनयवाक्यात् पक्षसत्वं प्रतिपाद्यते। निगमनवाक्यात् हेतोः किं रूपं प्रतिपाद्यते? निगमनवाक्यात् अबाधितत्वम् असत्प्रतिपक्षितत्वमिति रूपद्वयं प्रतिपाद्यते।